वेदाश्चत्वारो मीमांसा न्यायविस्तरः पुराणं धर्मशास्त्रञ्च विद्या ह्येता चतुर्दश भारतवर्षवाटिकायां संस्कृतशास्त्रवृक्षः प्राचीनकालादेव पुष्पितः फलितश्च। अस्य संस्कृतशास्त्रवृक्षस्य प्रधानमूलं चत्वारो वेदाः। उपमूलानि वेदांगानि शिक्षा व्याकरणं छन्दः निरुक्तं ज्योतिषं कल्पश्चेति षडङ्गानि सन्ति। अस्य संस्कृतशास्त्रवृक्षस्य शाखाः भाषाविज्ञानं नवदर्शनानि पुराणेतिहासौ धर्मशास्त्रं कर्मकाण्डं च सन्ति। अस्य पत्राणि कोशाः टीकाग्रन्थाश्च सन्ति। इत्थं धर्मार्थ काममोक्षाणां पुरुषार्थचतुष्टयानां संसाधकं साहित्यं संस्कृतशास्त्रसाहित्यम् अस्ति। वयं भारतीयाः संस्कृतसूत्रबद्धाः स्मः। एषा संस्कृतभाषा भारतदेशस्य प्राचीनतमा भाषा अस्ति। एषा देवभाषा इति लोके प्रसिद्धिः। संस्कृतभाषा अतीव मधुरा अस्ति। अस्याः भाषायाः व्याकरणं वैज्ञानिकम् अस्ति। संस्कृतं भारतस्य सांस्कृतिकभाषा अस्ति। महाभारत रामायणयोः कथा अपि संस्कृते अस्ति। भाषा श्रीहर्ष कालिदासादीनां भाषा संस्कृतभाषा अस्ति। संस्कृतं पठामः, संस्कृतं वदामः, संस्कृतं लिखामः। भारतधरणीयं मामकजननीयं भारतधरणीयं मामकजननीयं भुवमवतीर्णानाकस्पर्धिनी भुवमवतीर्णानाकस्पर्धिनी भारतधरणीयं मामकजननीयं भारतधरणीयं मामकजननीयं भारतधरणीयं मामकजननीयं इह भारतधरणीयं इह मामकजननीयं